श्री दत्तात्रेय श्रीदत्तात्रेयद्वादशनामस्तोत्रम् श्रीगणेशाय नमः अस्य श्री, श्री दत्तात्रेय श्रीदत्तात्रेयद्वादशनामस्तोत्रमन्त्रस्य परमहंसऋषिः श्री दत्ता परमात्मा देवता अनुष्टुप्छन्दः सकलकामनासिद्ध्यर्थे जपे विनियोगः प्रथमस्तु महायोगी द्वितीयः प्रभुरीश्वरः तृतीयश्च त्रिमूर्तिश्च चतुर्थो ज्ञानसागरः पञ्चमो ज्ञानविज्ञानं षष्ठः स्यात् सर्वमङ्गलं सप्तमः पुण्डरीकाक्षो अष्टमो देववल्लभः नवमो नन्ददेवेशो दशमो नन्ददायकः एकादशो महारुद्रः द्वादशः करुणाकरः एतानि द्वादशनामानि दत्तात्रेयमहात्मनः मन्त्रराजेति विख्यातं दत्तात्रेयहरः परः तापज्वरनिवारणम् राजद्वारे पथे घोरे संग्रमश जला गिरे गृहान्तरेरण्ये व्याघ्रचोरभयादिषु आवर्तने सहस्रेषु लभन्ते वाञ्छितं फलं त्रिकालं यः पठे नित्यं मोक्षसिद्धिमवाप्नुयात् दत्तात्रेयसदारक्ष्येद् दशः सत्यं न संशयः विद्यार्थी लभते विद्यां रोगिरोगात् प्रमुच्यते अपुत्रो लभते पुत्रं दरिद्रो लभते धनम् अभार्यो लभते भार्यां सुखार्थी लभते सुखं मुच्यते सर्वपापेभ्यो सर्वत्र विजयी भवेत् इति श्रीदत्तात्रेयद्वादशनामस्तोत्रं सम्पूर्णम् श्रीदत्तात्रेयार्पणमस्तु